अथ 14 सर्गः। अथ पञ्चवटीम् गच्छन्नन्तरा रघुनन्दनः आससाद महाकायम् गृध्रम् भीमपराक्रमम्। तम् दृष्ट्वा तौ महाभागौ वनस्थम् रामलक्ष्मणौ मेनाते राक्षसम् पक्षिम् ब्रुवाणौ को भवानिति। ततो मधुरया वाचा सौम्यया प्रीणयन्निव उवाच वत्स माम् विद्धि वयस्यम् पितुरात्मनः। सतम् पितृसखम् मत्वा पूजयामास राघवः। स तस्य कुलमव्यग्रमथ पप्रच्छ नाम च। रामस्य वचनम् श्रुत्वा कुलमात्मानमेव च आचचक्षे द्विजस्तस्मै सर्वभूतसमुद्भवम्। पूर्वकाले महाबाहो ये प्रजापतयो भवन् तान्मे निगदतः सर्वानादितः शृणु राघव। कर्दमः प्रथमस्तेषाम् विकृतस्तदनन्तरम् शेषश्च संशयश्चैव बहुपुत्रश्च वीर्यवान्। स्थाणुर्मरीचिरत्रिश्च क्रतुश्चैव महाबलः पुलस्त्यश्चाङ्गिराश्चैव प्रचेताः पुलहस्तथा। दक्षो विवस्वानपरोरिष्टनेमिश्च राघव। कश्यपश्च महातेजास्तेषामासीच्च पश्चिमः। प्रजापतेस्तु दक्षस्य बभूवुरिति विश्रुताः। षष्टिर्दुहितरो राम यशस्विन्यो महायशः। कश्यपः प्रतिजग्राह तासामष्टौ सुमध्यमाः। अदितिम् च दितिम् चैव धनूमपि च कालकाम्। ताम्राम् क्रोधवशाम् चैव मनुम् चाप्यनलामपि। तास्तु कन्यास्ततः प्रीतः कश्यपः पुनरब्रवीत्। पुत्रान् त्रैलोक्यभर्तॄन् वै जनयिष्यथ मत्समान्। अदितिस्तन्मना रामदितिश्च तनुरेव च। कालका च महाबाहो शेषास्त्वमनसो भवन्। अदित्याम् जज्ञिरे देवास्त्रयस्त्रिंशदरिन्दमा। आदित्या वसवो रुद्रा अश्विनौ च परन्तप। दितिस्त्वजनयत्पुत्रान् दैत्यांस्तात यशस्विनः। तेषामियम् वसुमती पुरासीत् सवनार्णव। धनुस्त्वजनयत्पुत्रमश्वग्रीवमरिन्दम। नरकम् कालकम् चैव कालकापि व्यजायत। क्रौञ्चीम् भासीम् तथा श्येनीम् धृतराष्ट्रीम् तथा शुकीम्। ताम्रातु सुषुवे कन्याः पञ्चैता लोकविश्रुताः। उलूकाञ्जनयत्क्रौञ्ची भासी भासान्यजायत। श्येनी श्येनांश्च गृध्रांश्च व्यजायत सुतेजसः। धृतराष्ट्री तु हंसांश्च कलहंसाश्च सर्वशः। चक्रवाकांश्च भद्रन्ते विजज्ञे सापि भामिनी। शुकीनताम् विजज्ञे तु नतायाम् विनता सुता। दशक्रोधवशा राम विजज्ञेऽप्यात्मसम्भवाः। मृगीम् च मृगमन्दाम् च हरीम् भद्रमदामपि। मातङ्गीमथ शार्दूलीम् श्वेताम् च सुरभीम् तथा। सर्वलक्षणसम्पन्नाम् सुरसाम् कद्रुकामपि। अपत्यन्तु मृगाः सर्वे मृग्या नरवरोत्तमा। वृक्षाश्च मृगमन्दायाः स्रुमराश्च मरास्तथा। ततस्त्विरावतीम् नाम जज्ञे भद्रमदासुता। तस्यास्त्वैरावतः पुत्रो लोकनाथो महागजः। हर्याश्च हरयोपत्यम् वानराश्च तपस्विनः। गोलाङ्गूलाश्च शार्दूली व्याघ्रांश्चाजनयत्सुतान्। मातङ्ग्यास्त्वथ मातङ्गा अपत्यम् मनुजर्षभा। दिशा गजम् तु काकुत्स्थः श्वेता व्यजनयत्सुतम्। ततो दुहितरौ रामसुरभिर्द्वे व्यजायत। रोहिणीम् नाम भद्रन्ते गन्धर्वीम् च यशस्विनीम्। रोहिण्यजनयद्गावो गन्धर्वी वाजिनः सुतान्। सुरसा जनयन्नागान् रामकद्रूश्च पन्नगान्। मनुर्मनुष्यान् जनयत् कश्यपस्य महात्मनः। ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश्च मनुजर्षभा। मुखतो ब्राह्मणा जाता उरसः क्षत्रियास्तथा।
पूर्वभ्याम् जज्ञिरे वैश्याः पद्भ्याम् शूद्रा इति श्रुतिः सर्वान् पुण्यफलान् वृक्षाननलापि व्यजायत विनता च शुकी पौत्री कद्रोश्च सुरसा स्वसा कद्रोर्नागसहस्रम् तु विजज्ञे धरणीधरान् द्वौ पुत्रो विनतायास्तु गरुडोऽरुण एव च तस्माज्जातोऽहमरुणात् सम्पातिश्च ममाग्रजः जटायुरिति माम् विद्धिष्येणी पुत्रमरिन्दमा सोऽहम् वाससहायस्ते भविष्यामि यदीच्छसि इदम् दुर्गम् हि कान्तारम् मृगराक्षससेवितम् सीताम् च तात रक्षिष्ये त्वयि याते स लक्ष्मणे जटायुषम् तु प्रतिपूज्य राघवो मुदा परिष्वज्य च सन्नतोऽभवत् पितुर्हि शुश्राव सखित्वमात्मवान् जटायुषा सङ्कथितम् पुनः पुनः स तत्र सीताम् परिदाय मैथिलीम् सहैव तेनातिबलेन पक्षिणा जगामताम् पञ्चवटीम् स लक्ष्मणो रिपून्दिधक्षञ्छलभानिवानलः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 14 सर्गः।